श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे चतुरशीतितमः सर्गः। वृत्रकथा। तथोक्तवति रामे तु भरते च महात्मनि लक्ष्मणोऽथ शुभं वाक्यम् उवाच रघुनन्दनम्। अश्वमेधो महायज्ञः पावनः सर्वपाप्मनां पावनस्तव दुर्धर्षः रोचतां रघुनन्दन। श्रूयते हि पुरा वृत्तं वासवेषु महात्मनि ब्रह्महत्यावृतः शक्रः हयमेधेन पावितः। पुरा किल महाबाहो देवासुरसमागमे पुत्रो नाम महान् आसीत् दैतेयो लोकसम्मतः। विस्तीर्णो योजनशतम् उच्छ्रितस्त्रिगुणं ततः अनुरागेण लोकां स्त्रीन् स्नेहात् पश्यति सर्वतः। धर्मज्ञश्च कृतज्ञश्च बुद्ध्या च परिनिष्ठितः शशास पृथिवीं स्फीतां धर्मेण सुसमाहितः। तस्मिन् प्रशासति तदा सर्वकामदुघामही रसवन्ति प्रसूनानि मूलानि च फलानि च। अपृष्टपच्या पृथिवी सुसम्पन्ना महात्मनः स राज्यं तादृशं भुङ्क्ते स्फीतम् अद्भुतदर्शनम्। तस्य बुद्धिः समुत्पन्ना तपः कुर्याम् अनुत्तमम्। तपो हि परमं श्रेयः सम्मोहमितरत् सुखम्। स निक्षिप्य सुतं ज्येष्ठं पौरेषु मधुरेश्वरं तप उग्रं समातिष्ठत् तापयन् सर्वदेवताः। तपस्तप्यति वृत्रे तु वासवः परमार्तवत् विष्णुं समुपसंक्रम्य वाक्यं एतदुवाचः। तपस्यता महाबाहो लोका वृत्रेण निर्जिताः बलवान् स हि धर्मात्मा नैवं शिक्ष्यामि शासितुम्। यद्यसौ तप आतिष्ठेत् भूय एवासुरेश्वरः यावल्लोका धरिष्यन्ति तावदस्य वशानुगाः। तं चैनं परमोदारम् उपेक्षसि महाबलं क्षणं हि न भवेद्वृत्रः क्रुद्धे त्वयि सुरेश्वर। यदा हि प्रीतिसंयोगं त्वया विष्णो समागतः तदा प्रभृति लोकानां नाथत्वम् उपलब्धवान्। स त्वं प्रसादं देवानां कुरुष्व सुसमाहितः त्वत्कृतेन हि सर्वं स्यात् प्रशान्तम् अरुजं जगत्। इमे हि सर्वे विष्णो त्वां निरीक्षन्ते दिवौकसः वृत्रघातेन महता त्वेषां साह्यं कुरुष्वः। त्वया हि नित्यशः साह्यं कृतमेषां महात्मनाम् असह्यम् इदमन्येषाम् अगतीनां गतिर्भवान् इति
आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 84तमः सर्गः।